वाङ्मयी प्रत्ययः तत्र अवादेशः भवति। तर्हि अवादेशः भूत्वा तत्र गव्य इति शब्दः भवति। गव्य इति शब्दः भवति। तर्हि गव्य इत्युक्ते पुनः गव्यशब्दात् तत्र पुनः नपुंसकलिङ्गरूपमस्ति गव्यम् इति नपुंसकलिङ्गं। तत्र किं भवति गव्यं सुप्रत्ययः अमादेशः इत्यादिकं गव्यम् इति तत्र पश्यतु अजादिप्रसङ्गः इति किमर्थम् इति प्रश्नः। अजादिप्रसङ्गे इति किमर्थम् उक्तम्? अर्थात् यत्र गोशब्दात् किं न भवति, गोशब्दात् यत्र यदि अजादिप्रत्ययः भवति तत्र तु किं न भवति, अयं यत् प्रत्ययः न भवति इति दर्शयितुं तत्र वार्तिके कः शब्दः अजादिप्रसङ्गः इति। तर्हि तत्र पश्यतु गोभ्यः हेतुभ्यः आगतम् इत्यर्थे गोमयम् इति शब्दः अस्ति। गोमयम् इति शब्दः, गोमयम् इति शब्दस्य तत्र किं भवति, प्रत्युदाहरणं पश्यतु। गोमय इति शब्दे तत्र तत्र आरम्भः मयट् इति प्रत्ययः अस्ति। तत्र मयट् प्रत्ययः भवति। तत्र मयट् प्रत्ययः भवति इति कृत्वा पश्यतु तत्र रूप्यप्रत्ययः भवति अथवा मयट् प्रत्ययः भवति। तादृशसन्दर्भे गोरूप्यम् इति रूपं भवति, गोमयम् इति रूपं भवति। तादृशस्थानेषु यत् प्रत्ययः न भवति तदेव भवन्तः पश्यन्तु। हेतुमनुष्येभ्यो अन्यतरस्याम्, हेतुमनुष्येभ्यो अन्यतरस्याम् इति तत्र अस्ति। तेन सूत्रेण रूप्यप्रत्ययः भवति। कस्मात् शब्दात्? गोशब्दात् रूप्यप्रत्ययः भवति चेत् गोरूप्यम् इति रूपं भवति। हेत्वर्थे गोरूप्यम्। मयट् वैतयो इति सूत्रेण तत्र किं भवति, रूप्यमयटौ इति तदपि अस्ति। तत्र मयट् प्रत्ययः अपि गोशब्दात् भवति। तर्हि गोमयम् इति शब्दः भवति। तर्हि तत्र प्रत्ययाः ये भवन्ति ते अजादिप्रत्ययाः न भवन्ति, ते तु हलादिप्रत्ययाः। रु इति अस्ति, र हल् अस्ति, मयट् मकारः हल् अस्ति। तर्हि हलादिप्रत्ययः, हलादिप्रसङ्गः तत्र अजादिप्रसङ्गः नास्ति। यत्र अजादिप्रसङ्गः नास्ति तत्र किं न भवेत्, तत्र यत् प्रत्ययः न भवेत् इति तत्र एतत् तत्र दर्शितमस्ति। तदेव प्रत्युदाहरणरूपेण आचार्यः तत्र एकम् उदाहरणं दर्शितवान्। गोमयम् इति शब्दः तत्र दर्शितः। तत्र गोभ्यः हेतुभ्यः आगतम् इति तत्र मयट् प्रत्ययान्तः शब्दः, सः अजादी नास्ति, हलादि प्रत्ययः। तेन कारणेन पूर्वोक्तवार्तिकेन अत्र यत् प्रत्ययः न भवति इति प्रत्युदाहरणं गोमयम्। अग्रे उत्सादिभ्यो अन्य इति सूत्रम्। उत्सादिभ्यो अन्य, उत्सादिभ्यो अन्य इत्यत्र किं भवति, गणः अस्ति। उत्सादिगणः अस्ति। गणपाठं द्रष्टुं शक्नुवन्ति। उत्स उदपान विकर विनत महानद महानस महाप्राण तरुण तलुन इत्यादि शब्दाः तत्र भवन्ति। पंक्ति जगति त्रिष्टुप् अनुष्टुप् जनपद भरत उशीनर ग्रीष्म पीलुगुण उदस्थान। भवतां पुस्तकस्य कदाचित् भवतां हस्ते कौमुदी अस्ति चेत् तस्य पृष्ठतः गणपाठः स्यात्। तस्मिन् गणपाठे एते शब्दाः भवन्ति। तत्र एतेभ्यः शब्देभ्यः अर्थात् उत्सादिगणे पठितेभ्यः शब्देभ्यः किं भवति, उत्सादिगणे पठितेभ्यः शब्देभ्यः प्राग्दीव्यतीयेषु अर्थेषु अन्य प्रत्ययः भवति इत्यर्थः। अत्र तद्धितप्रत्ययः अन्य इति तद्धितप्रत्ययः। प्राग्दीव्यतीयेषु अर्थेषु इति शेषः। अण अणि इञाद्य अपवादः, अण् इञ् इत्यादीनाम् अपवादः इति। तत्र उत्सादिभ्यो अन्य इति तत्र प्रत्ययः अन्य प्रत्ययः
अन्यप्रत्ययः भवति चेत् प्रक्रिया तु सरला अस्ति, किमपि नास्ति। तत्र उत्सः इति शब्दः, उत्सस्य अपत्याद्यर्थः। उत्स इति कस्यचित् ऋषेः नाम अस्ति। उत्स इति कोऽपि तत्र कश्चन ऋषिविशेषः, तस्य अपत्यम् इत्यर्थे तत्र उत्स शब्दात् अन्यप्रत्ययः, उत्स शब्दात् अन्यप्रत्ययः भवति चेत् उत्स अ। ञकारः इत् भवति, प्रक्रिया सरला। ञकारः इत् भवति चेत् ञित् अस्ति, सत्वरं स्मरणीयं। किं स्मरणीयम् अस्माभिः? एतद् किं सूत्रं? तद्धितेषु अचामादेः इति सूत्रेण तत्र किं भवति? आदिवृद्धि। उकारस्य आदिवृद्धिः भवति चेत् औ, औत्स। यस्य इति च इति अकारलोपः, औत्स शब्दस्य अकारस्य लोपः भवति। औत्स औत्स, सुप्रत्यये ऋत्वे विसर्गे औत्सः इति रूपं भवति। तत्र औत्सः इति रूपं, रैट्। अन्येपि रूपाणि तस्मिन् गणे ये अन्ये शब्दाः भवन्ति तेषां विषयेपि एवमेवं नियमः। अग्रे गच्छामः। अग्रिमम् एकं वार्तिकं महाभाष्ये दृष्टं साम इति सूत्रस्य यदा विवरणकालः तस्मिन् काले एतद् वार्तिकं पठितमस्ति। दृष्टं साम इति सूत्रभाष्ये सर्वत्र अग्निकलिभ्याठक् वक्तव्य इति वार्तिकं पठितम् इति। तत्र मनोरमायां मम कर्सर् तत्र दृश्यते। दृष्टं साम इति सूत्रभाष्ये सर्वत्र अग्निकलिभ्याठक् वक्तव्यः इति वार्तिकं पठितं। तदेव अग्रिमं वार्तिकम् अग्निकलिभ्यां ठक् वक्तव्यः इति। अग्रिमं वार्तिकं पश्यतु। अग्निकलिभ्यां ठक् वक्तव्यम्। यदा ठक् इति प्रत्ययः भवति तत्र किं भवति? तत्र कित् अस्ति सः प्रत्ययः। अग्निशब्दात् कलिशब्दात्, शब्दद्वयम्। अग्निशब्दः कलिशब्दः। अग्निः देवता अस्य, अग्निः देवता अस्य इति तत्र एतस्मिन् अर्थे। अनन्तरं पुनः कलिः देवता अस्य इत्यपि अर्थे तत्र किं भवति? तत्र ठक् इति प्रत्ययः भवति। तत्र ठक् प्रत्ययस्य ककारः इत् अस्ति। ककारः इत् अस्ति इति कृत्वा अयं प्रत्ययः कित् प्रत्ययः। अनन्तरं मम एकं तु वक्तव्यमस्ति। अयं ठप् प्रत्ययः भवति चेत् ठप् प्रत्ययस्य एय इति आदेशः भवति। तद् किञ्चित् एकं सूत्रमस्ति। आयनेयीनीयः फटकचकां प्रत्ययादीनाम् इति एकं सूत्रमस्ति। भवन्तः अनन्तरं तत्र पुस्तके द्रष्टुं शक्नुवन्ति। तद् अपरप्रकरणे अस्ति। आयन एय इय इत्यादि आदेशाः तत्र एकैकप्रत्ययस्य फाढ ख छ खाम् इति प्रत्ययाः दत्ताः। तेभ्यः यथासङ्ख्यम् अनुदेशः समान अनुदेशानुसारं तत्र प्रत्ययाः भवन्ति। तत्र ठक् प्रत्ययस्य तत्र एय इति आदेशः भवति। तर्हि तत्र अग्निः देवता अस्य इति अस्ति। अग्निः देवता अस्य इत्यर्थे अग्निशब्दः, अग्निशब्दात् तत्र ठक् प्रत्ययः भूत्वा तत्र ककारः इत्। तर्हि तत्र किं भवति? कित् अस्ति। तेन किति च इति सूत्रेण तत्र आदिवृद्धि। तर्हि आग्नि इति भवति ठक् प्रत्ययः। ठक् प्रत्ययस्य पुनः एय इति आदेशः। आयनेयीनीयानाम् इति कोऽपि गणे तं सूत्रं स्थापयति चेत् वरम्। आयनेयीनीयः इति सूत्रं। तेन सूत्रेण तत्र एय इति आदेशः। तर्हि आग्नि एय इति भवति। आग्नि एय। तत्र किं भवति? आग्नि एय इति स्थिते तत्र ईकारस्य लोपः यस्येति च इति सूत्रेण तत्र किं भवति? ईकारस्य लोपः भवति तद्धितप्रत्यये परे ईकारस्य लोपः। तर्हि आग्न एय इति भवति। आग्नेय, आग्नेय। तर्हि तत्र पुनरपि एकवारम् अग्नि ठ पुनः ठ प्रत्ययस्य एय आदेशः। आदिवृद्धि किति इति च आदिवृद्धि
आग्न ऐसेति च इति इकारलोपः आग्न एय आग्नेय आग्नेय शब्दः बहु प्रसिद्धः शब्दः प्रचलितः शब्दः तर्हि अयं शब्दः एवं व्युत्पन्नः आग्नेयम् इति कालेयम् इत्यपि सेम् समानमेव भवति कालेयम् इति तत्र कालेयः कालेयम् इति नपुंसकलिङ्गशब्दः कलि कलिदेवतास्य इति कालेयम् इति समानप्रक्रिया भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति तत्र एवं नास्ति इति तत्रैव मनोरमायां ठगि एयादेशे कित्वा कित्वाद् आदिवृद्धौ यस्येति च इति लोपः इति अपत्यादि विकारान्तार्थ साधारण प्रत्ययाः इति तत्र एकं प्रकरणं तत्र समाप्तम् इति अपत्यादि तत्र एतस्य प्रकरणस्य नाम अस्ति अपत्यादि विकारान्तार्थ साधारण प्रत्ययाः इति सामान्यतः अस्य प्रकरणस्य तद्धिते साधारण प्रत्यय प्रकरणम् इति उच्यते तद्धिते साधारण प्रत्यय प्रकरणम् इति उच्यते वस्तुतः भिन्नं भिन्नं किमपि नास्ति अग्रे अपत्याधिकार प्रकरणं तद् अनुवर्तते तत्र अग्रे तत्र अपत्याधिकार प्रकरणे तत्र प्रथमं सूत्रमस्ति स्त्री पुंसाभ्यां नञ्स्नञौ भवनात् इति अस्ति सूत्रमस्ति सूत्रमेकवारं भवन्तः पठितुं शक्नुवन्ति स्त्री पुंसाभ्यां नञ्स्नञौ भवनात् इति सूत्रम् स्त्री पुंसाभ्यां नञ्स्नञौ भवनात् इति भवनात् इत्युक्ते भवनशब्देन तत्र एकं सूत्रमस्ति अग्रे पठन्ति धान्यानां भवने क्षेत्रे खञ् इति अस्ति पश्यतु अत्र दृश्यते धान्यानां तत्र भवने क्षेत्रे खञ् धान्यानां भवने क्षेत्रे खञ् इति तत्र विवक्षितम् इति तत्र भवने इति भवनात् इति तत्र प्राग्दीव्यता इत्यतः प्राग् इति अनुवृत्तं तर्हि किमस्ति तत्र सूत्रार्थः एवमस्ति धान्यानां भवने इत्यतः प्राक् अर्थेषु स्त्रीपुंसाभ्यां क्रमाद् नञ्स्नञौ भवतः इति स्तः इत्यर्थः तत्र प्राक् इति शब्दस्य अनुवृत्तिः अस्ति तत्र धान्यानां भवने क्षेत्रे खञ् इति 521 सूत्रमस्ति ततः पूर्वं प्राक् तत्र किमस्ति 521 पूर्वं 51 अन्तिमसूत्रपर्यन्तं पञ्चमाध्यायस्य प्रथमपादस्य अन्तिम तावत्पर्यन्तं तत्र किमस्ति धान्यानां भवने क्षेत्रे इति सूत्रस्य पूर्वसूत्रपर्यन्तं ये अर्थाः कथिताः तत्रापि एवम् अपत्यार्थः अस्ति तत्र भवः इति भवार्थः अस्ति तस्य समूहः इति समूहार्थः अस्ति एतेषु अर्थेषु तत्र किं भवति स्त्री शब्दात् अनन्तरं पुंस शब्दात् हेतौ प्रत्ययौ स्तः कौ प्रत्ययौ स्त्री शब्दात् यथासंख्यम् अनुदेशः समानं संख्यानुसारम् अस्ति तत्र स्त्री शब्दात् नञ् इति प्रत्ययः पुंस शब्दात् किं भवति स्नञ् इति तत्र स्नञ् इति प्रत्ययः भवति इति प्रत्ययद्वयं तत्र स्थानीद्वयं प्रत्ययद्वयं तत्र स्थानी तत्र एवं तद् स्त्री शब्दात् नञ् प्रत्ययः पुंस शब्दात् किं भवति स्नञ् प्रत्ययः भवति कस्मिन् अर्थे तत्र उक्तं प्रागर्थेषु इति उक्तं प्राग् कस्य प्रागर्थेषु धान्यानां भवने क्षेत्रे खञ् इति सूत्रस्य पूर्वसूत्रात् पूर्वसूत्रपर्यन्तं ये अर्थाः प्रतिपादिताः तेषु अर्थेषु इत्यर्थः तेषु अर्थेषु ते के अर्थाः तदपि मया उक्तं तत्र भवः तस्य वासः अथवा तत्र किं तस्य समूहः इत्याद्यर्थेषु तत्र तद्धितप्रत्ययः भवति इत्यर्थः तत्र तद्धितप्रत्ययः भवति इत्यतः प्रागर्थेषु स्त्रीपुंसाभ्यां क्रमाद् यथासंख्यमनुदेशः समानम् इति सूत्रमत्र स्मरतु क्रमाद् नञ् स्नञौ स्तः
स्त्रीशब्दाद् नञ्यप्रत्ययः पुंसशब्दाद् स्नञ्यप्रत्ययः च स्तः इति अर्थः। वयम् एतस्य प्रक्रियामपि पश्यामः। तत्र पश्यतु, उदाहरणमस्ति। तत्र स्त्रैणः इति एकः शब्दः, पौस्नः इति अपरः शब्दः। स्त्रैणशब्द पौस्नशब्दादिकं लौकिकव्यवहारे बहु प्रसिद्धाः शब्दाः। स्त्रैणम् इति स्त्रैणभावः इत्यादिकं वयं वदामः। स्त्रैणम् इत्युक्ते स्त्रियाः अपत्यम् अथवा स्त्रीषु भवः, स्त्रीणां समूहः इत्यादि तस्य विग्रहः भवति। स्त्रैणशब्दस्य स्त्रियः अपत्यम् अथवा स्त्रीषु भवः अथवा स्त्रीणां समूहः इत्याद्यर्थे स्त्रैणम् इति शब्दः। एवमेव पुंसः अपत्यं, पुंसि भवः, पुंसां समूहः इति तत्रापि एवमेवं तत्र भवति पुंसः इति। तर्हि स्त्रैणम् इति मूलशब्दः स्त्री। स्त्रीशब्दात् नञ्, जकारस्य इत्संज्ञालोपः। तर्हि नित् अस्ति इति आदिवृद्धि। तर्हि किं भवति रूपं? स्त्रै। स्त्री अस्ति खलु, इकारस्य वृद्धि, तर्हि स्त्रै। स्त्रैण, स्त्रैण। तत्र नकारस्य णत्वम्, सकारस्य णत्वं। तर्हि तत्र णत्वे तत्र किं भवति? स्त्रैणः इति रूपं भवति। स्त्रैण इति प्रातिपदिकं, स्त्रैण इति प्रातिपदिकं। तस्मात् प्रथमा एकवचने सुप्रत्यये सर्गे स्त्रैणः इति रूपं भवति। राइट? अग्रिमम् अस्ति पौंस्नः। पौंस्नः इति उदाहरणं। पौंस्नः इत्युक्ते पूर्वमेव मया उक्तम्, अत्र बालमनोरमायां दृश्यते भवतां पुरतः स्क्रीन् मध्ये। पुंसः अपत्यं, पुंसः भवः, पुंसः समूहः इत्यादि विग्रहः। तस्मिन् विग्रहे तत्र पौंस्नः इति शब्दः भवति। पौंस्नः शब्दः भवति। तर्हि तत्रापि एकवारं पश्यामः वयं। पुंस शब्दः, मूलशब्दः पुंस। पुमस स्न इति भवति, स्न प्रत्ययः भवति। तत्र पुंस इत्यस्य सकारस्य लोपः भवति संयोगान्तस्य लोपः इति सूत्रेण। पुमस इति अस्ति खलु, तत् पुमस, तस्य मकारस्य लोपः, सकारस्य लोपः भवति संयोगान्तस्य लोपः। तर्हि पुम् इति अवशिष्यते तत्र। पुम् इति अनन्तरं स्न, आदिवृद्धि, पौम् इति भवति। पु इति अस्ति उकारः, उकारस्य आदिवृद्धौ पौ इति भवति, पौम् इति भवति। पौंस्नः इति उदाहरणं। तत्र पौंस्न इति प्रातिपदिकं भवति। पौंस्न इति प्रातिपदिकात् तत्र किं भवति? तत्र एवं भवति। तत्र एक लघुविषयः वक्तव्यः अस्ति, तत्समाप्य वयम् अत्र अद्य समापयामः। तत्र एवमस्ति, यदि किं वदामः, तस्य एवमस्ति, तद्वत् इति भवति। यदि स्त्रियः इव इति यदि भवति, तेन तुल्यं क्रिया चेद्वति इति अस्ति। यदा तेन तुल्यम् इत्यर्थे यदि भवति चेत् तत्र तु किं नास्ति, तत्र तु अयं प्रत्ययः न भवति इति अस्ति तत्र। तदेव तत्र आचार्यः बालमनोरमायां वदति। तत्र तस्य अर्थे स्त्री पुंस तेन तुल्यं क्रिया चेत् वति इति वति प्रत्ययः वक्ष्यते। अग्रे वति इति प्रत्ययः भवति, तेन तुल्यं क्रिया चेत् वति। यदा वयं वदामः न, एषः पुत्रवत् अस्ति, पुत्रीवत् अस्ति, गुरुवत् अस्ति, ज्येष्ठवत् अस्ति इत्यादि, तेन तुल्यं क्रिया चेत् वति इति वति प्रत्ययः भवति। यत्र वति प्रत्ययः भवति तत्र वत्यर्थः, अर्थात् तेन तुल्यं क्रिया इति वत्यर्थः। वति प्रत्ययस्य अर्थः अस्ति तेन तुल्यं क्रिया। यदा उदाहरणं, यदा मम क्रिया, यदा एकः अस्ति, तस्य क्रिया ज्येष्ठस्य ज्येष्ठेन तुल्यम् अस्ति चेत् सः ज्येष्ठवत्। एकया सह क्रिया पुत्रवत् अस्ति एकेन सह, तर्हि सः पुत्रवत्, एषः पुत्रवत् अस्ति। एका पुत्री व्यवहारः अस्ति चेत् पुत्रीवत् भवति। कोऽपि गुरु नास्ति, परन्तु अहं गुरुवत् व्यवहरामि, सा गुरुणा इव मम कृते, तर्हि गुरुवत् इति प्रयोगः भवति।
एतत् सर्वं वति प्रत्ययस्य अर्थः। तेन तुल्यं क्रिया इत्यर्थे पुत्रेण तुल्यं क्रिया अस्ति चेत् पुत्रवत्, पुत्र्या तुल्यं क्रिया अस्ति चेत् पुत्रीवत्, गुरुणा तुल्यं क्रिया अस्ति चेत् गुरुवत्, पित्रा तुल्यं क्रिया अस्ति चेत् पितृवत्, मात्रा तुल्यं क्रिया अस्ति चेत् मातृवत् इति प्रयोगः। मातृवत्, पुत्रवत् एवं प्रयोगः भवति। तर्हि वत् इति तेन तुल्यं क्रिया इत्यर्थे भवति। तर्हि वति प्रत्ययः भवति। तस्मिन् वत्यर्थे किं न भवति? स्त्री शब्दात् अथवा पुं शब्दात् किं न भवति? अयं प्रत्ययः न भवति, अन्यस्नन्य न भवति इति तत्र तस्य अर्थः। तदपि वस्तुतः वत्यर्थः अपि अन्तर्भूतः एतस्मिन्। प्राग्दि अर्थात् क्षेत्राणां सूत्रधान्यानां भवने क्षेत्रे खन्य इति सूत्रात् पूर्वं वति अर्थः अपि अस्ति, परन्तु अस्मिन् सन्दर्भे आचार्यः विशेषेण वदति स्त्री शब्दात् वा पुं शब्दात् वत्यर्थे अयं प्रत्ययः न भवति, एतौ प्रत्ययौ न स्तः। तर्हि तस्य प्रमाणं किमस्ति इति प्रश्नः। एतद् भवन्तः कथं वक्तुं शक्नुवन्ति एवं न भवति इति? तस्य कृते आचार्यः एतत् ज्ञापकं दर्शयति। आचार्यस्यैव पाणिनेः सूत्रमस्ति स्त्री पुंवत् च इति सूत्रं। तत्र पश्यतु, स्त्री पुंवत् इति आचार्यः प्रयोगं कृतवान्। अन्यथा आचार्यः तत्र पुंवत् इति वत्यर्थे यदि स्न प्रत्ययः भवति चेत् स्त्री पौस्न इति वक्तुं शक्नोति स्म। आचार्यः तथा न कृतवान्, तत्र स्त्री पुंवत् इति कृतवान्। तेन एतद् अवगन्तव्यं, वत्यर्थे किं नास्ति। पश्यतु, अत्र पठतु, वत्यर्थे न, अयं प्रत्ययः वत्यर्थे न भवति इति। वत्यर्थः नाम तेन तुल्यं क्रिया इति वत्यर्थः। तस्मिन् अर्थे न भवति, तत्र स्नं स्नन्यादेशः वा अथवा नन्यादेशः वा न भवति। तर्हि स्त्री पुंवच्च इति शब्दे पुंवत् इति शब्दः आचार्येण प्रयुक्तः, तद् अस्य ज्ञापकम् इति तत्र अस्ति। तेन तुल्यं क्रिया चेत् वति इति वति प्रत्ययः वक्ष्यते, तस्य अर्थे स्त्री पुंसाभ्यां नञ् न भवतः इत्यर्थः इति। तर्हि कुत इत्यतः आह, क्यों, अब कथं भवति एवं? स्त्री पुंवच्च इति ज्ञापकात्, अन्यथा पुंवद् इति निर्देशः अनुपपन्नः स्यात् इति भावः इति। तावत्पर्यन्तं पर्याप्तम् अस्माकम्। अग्रे तस्य चर्चा अस्ति, तदनन्तरं पश्यामः, इदानीम् आवश्यकता नास्ति। तर्हि एवम् एतद् सूत्रं समाप्तम्। अत्र स्त्रीवत् इति भवति, तस्य पुंवत् इति भवति। यदि प्रत्युदाहरणमिव शब्दद्वयं तत्र दर्शितं, स्त्रीवत् अनन्तरं पुंवत्, शब्दद्वयमपि वति प्रत्ययान्तः शब्दः। तेन तुल्यं क्रिया चेत् वति इति यदा सूत्रम् अग्रे भविष्यति, अस्मिन्नेव प्रकरणे तद् भवति। तस्मिन् सन्दर्भे तस्मिन् विषये वयम् अधिकं चिन्तयामः। इदानीम् एतावत् जानातु, यत्र वत्यर्थः भवति तत्र एतौ द्वौ प्रत्ययौ न भवतः। तत्र समानं स्त्रीवत् इति भवति, पुंवत् इति भवति। तावदेव इदानीं वदतु। तत्र लिखितमस्ति योगापेक्षं ज्ञापकं महाभाष्ये। हा, महाभाष्यस्य ज्ञापकमस्ति तद्, तत्र ज्ञापकं तत्र किमस्ति, तत्र पदस्य अस्तु नाम चिन्ता नास्ति। तत्र संयोगान्तरो कुत इत्याह स्त्रीपुंश्चेति भवति, नपुंवत् निर्देशः अस्तु। तत्र एव प्रश्नः अत्र किमस्ति, तत्र सूत्रे तु योगापेक्षं ज्ञापकम् इत्युक्ते एकयोगनिर्दिष्टानां सह वा प्रवृत्ति सह वा निवृत्ति इति एका परिभाषा अस्ति। का परिभाषा? भवतां समयः अस्ति वा? निमिषद्वयं वदामि अग्रे। एकयोगनिर्दिष्ट, यदि अहं वस्तुतः तद् किञ्चित् नेत्रे निमीलितवान्, तत्र न वदामि इति, परन्तु यदि कोऽपि पृच्छति चेत् वक्तव्यम्। एकयोगनिर्दिष्टानां सह वा प्रवृत्ति सह वा निवृत्ति इति अस्ति। तर्हि तत्र कथं भवन्तः स्त्री पुंवच्च इति सूत्रमस्ति खलु, तद् पूर्णं पुंवत् इति अस्ति निर्देशः, स्त्रीवत् इति निर्देशः नास्ति। सो भवन्तः कथं वक्तुं शक्नुवन्ति पुंवत् इति पुं शब्दात् स्नञ् न भवति इति? अस्तु,
तत्र स्त्री पुंवत् इति प्रयोगः अस्ति। परन्तु स्त्रीवत् इति सूत्रे नास्ति। स्त्रीवत् इति सूत्रे नास्ति चेत् स्त्री शब्दात् अयं निषेधः कथं द्रष्टुं वक्तुं शक्नुवन्ति? आचार्यः स्त्रीवत् पुंवत् इति शब्दद्वयस्य प्रयोगं न कृतवान्, एकस्य शब्दस्य प्रयोगं कृतवान्। किं? पुंवत्। स्त्रीवत् इति नास्ति। तर्हि स्त्रीवत् इति भवन्तः कथं स्वीकृतवन्तः? तत् कथं ज्ञापकं भवति? स्त्री शब्दात् नञ् अस्मिन् अर्थे न भवति इत्यस्य कथं एतत् सूत्रं ज्ञापकम्? तर्हि तस्य नियमः तत्र द्वन्द्वः अस्ति, अर्थात् एकयोगनिर्दिष्टः अस्ति। तत्र एकयोग एकसूत्रनिर्देशः अस्ति। तत्र एकयोगः तत्र स्त्री पुंसाभ्यां नञ् स्नञौ इति एकं पदमस्ति। तत्र नञ् स्नञौ इति एकपदनिर्देशः, एकयोगनिर्देशः। यत्र एकयोगनिर्देशः भवति तत्र तेषां प्रवृत्तिः भवति चेत् सहैव प्रवृत्ति, निवृत्ति भवति चेत् सहैव निवृत्ति भवति। एकयोगनिर्दिष्टानां सह वा प्रवृत्ति सह वा निवृत्ति। ये पूर्वतनछात्राः अत्र सन्ति तान् अहमेव एतं नियमं पाठितवान् परिभाष्यन्तुशेखरे, भवन्तः द्रष्टुमर्हन्ति। अथवा किञ्चित् भगिनीमण्डलस्य कार्यकालं स्मरतु, तत्र अहमेव पाठितवान् एकयोगनिर्दिष्टानां सह वा प्रवृत्ति सह वा निवृत्ति इति परिभाषाम्। अनन्तरं तत्रापि पुनः एकः विकल्पः अस्ति। तत्र एषा परिभाषा अपि अनित्या अस्ति, क्वचित् एकदेशोऽपि अनुवर्तते इत्यपि नियमः अस्ति। तत्र तदर्थं स्वरितप्रतिज्ञा भवति सूत्रे, तदर्थं स्वरितनिर्देशः भवति। यत्र स्वरितनिर्देशः भवति तत्र तु खण्डशः अपि अनुवृत्तिः भवति। अत्र यत्र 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 स्वरनियमः नास्ति तत्र तु खण्डशः न भवति। तत्र तु किं भवति? एकयोगनिर्दिष्टानां सह वा प्रवृत्ति। तदेव सूत्रे तत्र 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 बालमनोरमायाम् एकं वाक्यं किमस्ति? तदुक्तं भाष्ये योगापेक्षं ज्ञापकम् इति। तत्र योगस्य अपेक्षा अस्ति। तत्र योग इति एष एव एकयोग विषयः तत्र अस्ति। योगापेक्षम् इति तत्र। सो अहं पश्यामि अन्यत् किमपि तत्र वक्तव्यं नास्ति। तदेव तत्र न तु स्त्री शब्दात् नञभावमपि इति वाच्यं न स्नञोरेकसूत्रता एकसूत्रोपात्ततया वत्यर्थे स्नञभावे ज्ञापिते सति स्त्री शब्दात् नञभावस्यापि लाभात् ज्ञापकस्य सामान्यापेक्षत्वात् इति मनोरमा। अनन्तरं भवन्तः मनोरमा तत्र पठितुं शक्नुवन्ति। तर्हि अहं पश्यामि वयम् अत्र इदानीं तिष्ठामः। अद्य श्वः द्विगोर्लुकनपत्ये इति सूत्राद् वयं श्वः आरम्भं कुर्मः। अद्यतन प्रक्रियाः याः उक्ताः प्रतिपादिताः ते कृपया कोऽपि गणे स्थापयन्ति चेत् अन्येपि द्रष्टुं शक्नुवन्ति। किञ्चित् आयनेयनीयसूत्रस्यापि किञ्चित् तत्र कोऽपि लिखति चेत् वरं। तावदेव। हर्षः अस्ति वा अत्र? भवतः प्रश्नः समाप्तः खलु? आम् आम्। कोऽपि संशयः अस्ति वा? न नास्ति खलु? आम्, योग्यम्। अद्य प्राक्शास्त्रीतः के सन्ति? हर्षः अस्ति, शिवली अस्ति, हिमांशु दृश्यते, सुदर्शनः अस्ति वा? अस्ति। रैट् रैट्। आं महोदय। अस्तु, दृष्टं मया, दृष्टम्। अस्तु, तर्हि वयम् अद्य इदानीं शिवली बहु सम्यक् हसति उपविश्य, व्याकरणं सम्यक् अवगतवती इति मन्ये। अस्तु, इदानीं वयम् अत्र समापयामः।